सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। द्वितीयजागतिकयुद्धकालः सः। भारतीयं सेनादलं बर्मादेशं प्रति प्रेषितम् आसीत्। तत्र बलूचदलनामकेन सैन्यादलेन यत् साहसं प्रदर्शितं ततः आङ्ग्लैः विजयं प्राप्तुं शक्तम्। बलूचदले भण्डारीरामनामकः योद्धा शत्रूणां प्रहारान् सहमानः एव वीरावेशेन युद्धं कृत्वा रणरङ्गे एव प्राणवियोगं प्राप्नोत्। एतादृशं शौर्यं प्रदर्शितवते सैनिकाय रणरङ्गे एव विक्टोरिया क्रास् नामकं गौरवपदकं दीयते। किन्तु आङ्ग्लसैन्याधिकारी भण्डारीरामाय तस्याः शौर्यप्रशस्तेः दाने न समुत्सुकः। एतद् असहमानः भण्डारीरामस्य सुहृद् सहकारीसैनिकान् मेलयित्वा प्रतिभटनं कृतवान्। एतस्य परिणामतः भण्डारीरामाय विक्टोरिया क्रास् नामिका शौर्यप्रशस्तिः दत्ता। प्रतिभटने धैर्यं कृतवतः मित्राय शौर्यप्रशस्तिप्रदाने समर्थस्य तस्य सैनिकस्य नाम आसीत् महमद् उस्मान् इति। एतस्याः घटनायाः अनन्तरं सैन्ये तस्य नाम सुविख्यातं जातम्। अनेकेषु युद्धेषु भागं वहन् महत् शौर्यं प्रदर्शयन् उस्मान् वर्यः ब्रिगेडियर् पदं प्राप्नोत्। बलूचदलस्य उच्चाधिकारिषु द्वितीयः जातः अपि। तदीयं देशप्रेम असदृशम् आसीत्। 1797-तमे वर्षे भारतस्य विभागः जातः। तदवसरे निर्णीतं यत् बलूचदलं पाकिस्तानाधीनं स्यात् इति। किन्तु ब्रिगेडियर् उस्मान् वर्यः पाकिस्तानस्य अधीनतां न अङ्गीकृतवान्। भारतेन मह्यं सर्वमपि दत्तम्, अतः भारतं त्यक्तुम् अहं न सज्जः। भारतमातुः सेवायै सन्ति मम प्राणाः इति। सेनामुख्यम् अवदत् ब्रिगेडियर् उस्मान् वर्यः, भवान् इस्लाममतीयः, पाकिस्तानं मुसल्मानानामेव देशः, अतः पाकिस्तानस्य अधीनतयाः अङ्गीकारः एव न्यायः। सेनामुख्येन उक्तम्, अहं भारतीयः, मम जीवने प्राथम्यं तु भारतीयतायाः एव। अहं केन mateन सम्बद्धः अस्मि इति तु अत्र गौणम्। मम श्रद्धा तु भारतभूमौ एव इति दृढस्वरेण अवदत् ब्रिगेडियर् उस्मान् वर्यः। बलूचदलं समग्रं पाकिस्तानाधीनं भविष्यति। एतावत्पर्यन्तं भवान् आसीत् बलूचदलीयः। यदि भवान् इदानीम् अस्मद्दलं त्यजेत् तर्हि अग्रे कदाचित् अस्मद्दलीयं लक्ष्यीकृत्य गोलकास्त्रप्रयोगं कुर्यादपि ननु? सेनामुख्यः अवदत्। शत्रुं लक्ष्यीकृत्य गोलाकास्त्रप्रयोगः सैनिकस्य परमधर्मः। यदि भवद्दलीयाः भारतं विरुद्ध्य युद्धं कुर्युः तर्हि भवतः उद्दिश्यमपि मया गोलकास्त्रप्रयोगः क्रियेत एव। धिक् अविवेकिन्, एतावत् दार्ष्ट्यं तव? मदनुयायिनः आदिश्य त्वा शुनकमारं मारयिष्यामि पश्य। सेनाधिकारी क्रोधेन अगर्जत्। मम हस्ते सन्ति शस्त्राणि, न तु क्रीडनकानि, ब्रिगेडियर् उस्मानः अवदत्। तद् वशीकरिष्यते अस्माभिः। शस्त्रं वशीकुर्युः भवन्तः, न तु मम शौर्यम् इति पुनरपि धैर्येण अवदत् ब्रिगेडियर् उस्मान् वर्यः। तस्य मुखं क्रोधेन पश्यन् ततः निर्गतवान् सैन्याधिकारी। 1848-1900-तमे वर्षे पाकिस्तानेन हठात् आक्रमणद्वारा भारतस्य केचन भूभागाः वशीकृताः। तेषां प्रतिप्राप्तये प्रवृत्ते युद्धे ब्रिगेडियर् उस्मान् वर्यस्य एव नेतृत्वम् आसीत्। अपायस्थितौ अपि युद्धं कृत्वा पाकिस्तानाक्रान्तान् बहून् भूभागान् प्रतिप्राप्य नौशेरा नामकस्य प्रदेशस्य प्रतिप्राप्तौ प्रमुखं प्राप्तम् ऊढ्वा सः नौरेश् का शेर् इति ख्यातिं प्राप्नोत। 1848-1900-तमे वर्षे जुलै मासस्य 3 दिनाङ्के तेन शत्रूणां प्रहारं प्राप्य रणरङ्गे एव प्राणत्यागः कृतः।